च विविक्तसेविलग्भाषी यतवाक्याय मानसा ध्यानयोगापरा नित्यं वैराग्यं सामुपाश्रितम् अहंकारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्ममं शान्तं ब्रह्मभूयाय कल्पते ब्रह्मभूतप्रसन्नात्मा न शोचति न काङ्क्षति समं सर्वेषु भूतेषु मद्भक्तिं लभते परां भक्त्या मामाभिजानाति याव्यानश्चास्मि तत्त्वतं ततो मां तत्त्वतो ज्ञात्वा विशते तदनन्तरं सर्वकर्मण्यपि सदा कुर्वन्नो मत्पदाश्रयाः मत्प्रसादावमाप्नोति शाश्वतं पदमव्ययम् चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्पराः बुद्धियोगमुपाश्रित्य मच्चित्तं सततं भव मच्चित्ता सर्वदुर्गाणि मत्प्रसादात् नश्यसि चेद्वामहंकारा न चोश्रसि न विंशसि यदा अहंकारमाश्रित्य न योत्स इति मन्यसे मिथ्येष व्यवसायस्ते प्रकृतिस्त्वां नियोक्ष्यति स्वभावाजने कौन्तेय निबद्धं स्वेन कर्मणा कर्तुं येच्छसि यन्मोहा करिष्यस्य विशोपित ईश्वरः सर्वभूतानां हृद्देशेऽर्जुन तिष्ठति भ्रामया सर्वभूतानि यन्त्ररूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं सारं प्राप्स्यसि शाश्वतम् इति ते ज्ञानमाख्यातं गुह्यात् गुह्यतरं मया विमृश्यैतदेशेन यद्येच्छसि तथा कुरु सर्वगुह्यतमं भूयः शृणु मे परमं वचः इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हितं मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामैवैष्यसि सत्यं ते प्रतीचामे प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः इदं ते न तपस्काय न भक्ताय कदाचन न च शुश्रूषवे वाचं न च मां शोभिसूयति यैमं परमं गुह्यं मद्भक्तेष्वभिधास्यति भक्तिं मयि परां कृत्वा मामेवैष्यत्य संशयः न च